नाम सर्वांगभूषावृतां नीलाश्मद्युतिमासराजलसतां सेवे महाकालिकां यामास्तौ सपिते हरः कमलजो हन्तुं मधुं कैटवम् ओम नाभ्य आदिगंत्र सुगम श्रीस्नोर्धव्य संवर्धदः पद्भ्यां भूमृदे सहस्रोता तथा लोकम् अकल्पयन् श्रीश्वदे लक्ष्मीश्च पदन्यं अहोरात्रि पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् ईशन्निखाण अमुम् इखाण सर्वलोकम् इखाण अन्नपूर्णे सदा पूर्णे शंकर प्राण वल्लभे ज्ञान वैराग्य सिद्ध्यर्थं भिक्षां देहि च पार्वती शर्करा खंड खाद्यानि दधे श्रीघृतानि च आहारं भक्षभोज्यं च नैवेद्यं प्रतिगृह्यताम् ओम हरे